वागर्थाविव संपृक्तो वागर्थ प्रतिपते जगतः पितरो वन्दे पार्वती परमेश्वरो। अहं डॉक्टर राजकुमारः, अद्य कार्यक्रमस्य संयोजकः। संस्कृतशौर्यम् अनुसन्धान संस्थान वाराणसीतः अद्य 11 दिनाङ्कः ई कॉन्फ्रेंस तस्य विषयः अस्ति राष्ट्रीय शिक्षा नीति 2020 के संदर्भ में भारतीय ज्ञान परंपरा। अद्य कार्यक्रमस्य विशिष्ट वक्ता डॉक्टर जी उमा नरसिंह मूर्ति। भवान् सहायकाचार्यः शिक्षाशास्त्र विभागः केन्द्रीय संस्कृत विश्वविद्यालयः तिरुपतितः। अद्य कार्यक्रमस्य व्याख्यानस्य विषयः किम् अस्ति यथा विशिष्टवक्ता महोदयेन कार्यक्रमस्य विषयः किं 2020 राष्ट्रीय शिक्षा नीति परिप्रेक्ष्ये समता मूलिका समावेशी शिक्षा। महोदयस्य शिक्षाशास्त्रे बहु कार्यं कृतवान्। तस्य अनेक पुस्तकानि शोधपत्राणि च प्रकाशितवन्तः। महोदयस्य अद्य कार्यक्रमस्य संयोजकरूपेण अहं हार्दिक स्वागतम् अभिनन्दनं करोमि। कार्यक्रमस्य अध्यक्षः प्रोफेसर नीलाभ तिवारी गुरुवर्यस्य पक्षतः अहं हार्दिक स्वागतम् अभिनन्दनं करोमि। संस्कृतशौर्यम् अनुसन्धान संस्थान सदस्यगण रूपेण अहं सर्वस्य कृते स्वागतम् अभिनन्दनं करोमि। कार्यक्रमस्य यदा वक्ता अस्ति वक्ता कृते अपि अहं वक्तायाः कृते अपि हार्दिक स्वागतम् अभिनन्दनं करोमि। आगच्छतु अद्य विशिष्टवक्ता मुखेन किं किं नूतन राष्ट्रीय शिक्षा नीति किं संस्कृत विषये समता मूला किं किं ज्ञानस्य मुख्यबिन्दुः आगच्छतु शृणोमि। महोदय। यो भूतं च भव्यं च सर्वं यस्यात् अधितिष्ठति स्वर्यस्य च केवलं तस्मै ज्येष्ठाय ब्रह्मणे नमः। तस्मै ज्येष्ठाय ब्रह्मणे नमः। नमः सभायै सभा सरस्वत्यैश्च। अस्याः सभायाः अध्यक्षरूपेण प्रोफेसर नीलाभ तिवारी महोदयेभ्यः अस्याः व्याख्यानमालायाः आयोजकेभ्यः डॉक्टर राजकुमार महोदयेभ्यः हार्दान् नमस्कारान् प्रकटीकरोमि, धन्यवादान् च। एवमेव अद्यतन अस्मिन् संस्कृतशौर्यम् अनुसन्धान संस्थया आयोज्यमानायाः अस्याः व्याख्यानमालायाः एकादशम्यां व्याख्यानमालायां सर्वेभ्यः स्वागतम्। अस्मिन् सत्रे या अस्यां व्याख्यानमालायां मम विषयः वर्तते 2020 राष्ट्रीय नवशिक्षा नीतेः परिप्रेक्ष्ये समतामूलिका समावेशी शिक्षा इति। अत्र सर्वप्रथम वयं सर्वे जानीमः 2020 नवशिक्षा नीतिः इयं राष्ट्रीय शिक्षा नीतिः भारत सर्वकारेण 2020 तमे वर्षे जुलाई मासस्य 29 दिनाङ्के उद्घोषिता आसीत्। एवमेव इयं शिक्षा नीतिः 1986 शिक्षानीतेः अनन्तरम् अत्यन्तं बृहत् परिवर्तनं दृश्यते। इयं शिक्षानीतिः अत्यन्तं 1986 अनन्तरम् इदं प्रथमं परिवर्तनं दृश्यते। अनन्तरम् अस्याः शिक्षानीतेः अध्यक्षः अन्तरिक्ष वैज्ञानिकः के कस्तूरीरङ्गन् महोदयः अस्ति। अस्यां शिक्षानीत्यां 27 विषयाणाम् उपरि उल्लेखाः उद्यन्ते। तत्र तेषु विषयेषु अन्यतमः विषयः समतामूलिका समावेशी शिक्षा इति। एवमेव अस्याः शिक्षानीतेः
यदि उद्देश्यानि वयं पश्यामः, भारतीय छात्रान्, भारतीय जनान् भारतीय संस्कृतिभिः, भारतीय ज्ञानपरम्परया सह संयोजनं विकासं च भारतीय शिक्षा व्यवस्थायां नमनीयतायाः आनयनं, भारतीय छात्रेषु संरचनात्मक शक्तेः विकासकरणं, भारतीय छात्राणां कृते गुणवत्तापूर्ण शिक्षायाः प्रदानम्, अनुसन्धान क्षेत्रस्य अधिकं प्राधान्यं दातव्यम् इति मत्वापि इयं शिक्षानीति आगता। भारतीय भाषाणां कृते अधिकं प्राधान्यं दातुम्, एवं सर्वेभ्यः समान अवसरः शिक्षायां स्यात् इति शिक्षानीति अस्मान् प्रबोधयति। एतानि प्रमुख उद्देश्यानि भारतीय नवशिक्षानीतेः वर्तन्ते। एवमेव वयं पश्यामः, भारतीय शिक्षानीति, या शिक्षानीति इदानीं 2020 मध्ये आगता, तत्र समावेशी शिक्षा विषये किमर्थम् अधिकं प्राधान्यं दत्तम् इत्युक्ते, ततः पूर्वं किञ्चित् अस्माभिः ऐतिहासिक परिप्रेक्ष्ये भारतदेशे अथवा विदेशेषु वा ये जनाः दिव्यांगजनाः भवन्ति, ये जनाः समाजेन वञ्चिताः जनाः सन्ति, ये निर्धनाः सन्ति, ये मातापितरौ विहीनाः सन्ति, तैः साकं, तेन साकं कीदृशं व्यवहारः पूर्वं 1900 शताब्द्यां यदि वयं पश्यामः, अवगन्तुं शक्नुमः तत्र किं जातं तैः साकं। तत्र ऐतिहासिक परिप्रेक्ष्ये यदि वयं पश्यामः, प्राचीनकाले यदि यस्मिन् कस्मिन् गृहे दिव्यांगजनाः भवतु अथवा अन्य कारणेन अपाङ्गः छात्रः, विद्यार्थी यदि यस्मिन् कस्मिन् परिवारे जन्म प्राप्तवान् चेत् तस्य जन्म अभिशापरूपेण, देवतानां क्रोधकारणेन दण्डरूपेण प्राप्तम् इति अपि पूर्वं मनसि आसीत्। तैः साकं दुर्व्यवहारः कुर्वन्ति स्म, तैः किञ्चित् दूरे तिष्ठन्ति स्म। यदि यस्मिन् कस्मिन् गृहे दिव्यांगछात्रः भवतु, अपाङ्गछात्रः भवतु, तत्र यदि जन्मं प्राप्तवान् चेत् दौर्भाग्यमिति मनुते स्म केचन। तदानीं दिव्यांगछात्रे साकं कोऽपि वार्तालापं न कुर्वन्ति स्म, मैत्री साहाय्यं न कुर्वन्ति स्म। एवं सर्वे तान् अस्पृश्य भावनया पश्यन्ति स्म। अपवित्रमिति अपि भावना आसीत्, असूयादि भावना भवन्ति स्म। एवं यदि वयं प्राचीनकाले 1900 शताब्द्यां यदि वयं पश्यामः, एवं दृश्यते। सर्वत्र वयं द्रष्टुम् इदानीमपि यत्र कुत्रापि पुस्तकेषु भवन्तु, तैः साकं कथम् अस्माकं समाजः कथं व्यवहरति इति विषये पश्यामः चेत्, कुत्रचित् दिव्यांगछात्रेषु विस्फोटकपदार्थान् संस्थाप्य युद्धेषु प्रतिविरोधिदलेषु अपि प्रेषयन्ति स्म। तथा तैः साकं व्यवहारः आसीत्। अतः केचन किं कुर्वन्ति, केचन एवमपि कुर्वन्ति स्म, दिव्यांगछात्रः यदि गृहे जन्मं प्राप्तवान् चेत् तान् नीत्वा अरण्येषु, पर्वतेषु या रेल्वे ट्रैक् मध्ये कुत्रापि त्यजन्ति स्म। एवं तैः साकम् अन्यायरूपेण आसीत्। एवम् अन्यायः केनापि न सह, केनापि भारतीयः भवतु, अस्माकं मनुष्यजन्मं यः कोऽपि प्राप्तवान्, तेषां सर्वेषाम् अधिकारः अस्ति जीवनं यापितुं, जीवनं सर्वेषां समानरूपेण स्यात् इति भावनया सर्वत्र भारतीय शिक्षानीतौ, एवमेव पूर्वमपि पुनरावास परिषद् इति नाम्ना बह्व्यः योजना अपि आगताः। तत्र तैः साकं समन्यायः भवतु, दिव्यांगछात्राः भवतु, निर्धनाः भवतु, समाजेन वञ्चिताः ये निर्धनाः महिलाः भवतु, एतैः सह समन्यायः भवतु इति भावनया
बहव्यः नीतयः आगताः। तद्वदेव अस्यां शिक्षानीत्याम् अपि बहून् विषयान् उक्तवन्तः। इदानीं भवन्तः अवगतवन्तः प्राचीनकाले कथं तैः साकं व्यवहरन्ति स्म जनाः। इदानीम् अग्रे यदि वयं पश्यामः समावेशिशिक्षाविषये किञ्चित् अवलोकयामः। सम् आङ् इति पूर्वक सम् आङ् इति उपसर्गपूर्वकं प्रवेशार्थे विश् धातोः परे स्त्रीलिङ्गार्थे ङि प्रत्यये कृते सति समावेशि इति शब्दः निष्पन्नः। यत्र सर्वेभ्यः शिक्षायाम् आवश्यकतानुसारं समानवसरः दीयते सा शिक्षा समावेशि शिक्षा। तत्र केनापि सह जातिकारणेन समाजवर्गादिकारणेन शिक्षायां भेदभावः न भवतु। यः अपाङ्गः भवतु दिव्याङ्गः भवतु सर्वेषां कृते समभावनया यदि यदि दृष्टिना बाधितः कर्णेन बाधितः अथवा पादेन कञ्जरः स्यात् तस्य कृते तद् आवश्यकतानुगुणम् उपकरणानि दत्वा सामान्यजनैः सह शिक्षां दद्युः इति तत्र विचारः वर्तन्ते। यदि ये दिव्याङ्गछात्राः भवन्ति तेषां कृते समानरूपेण दातुं किञ्चित् क्लेशः भवति, तदर्थं किं करणीयं, तत्सम्बद्धं शैक्षिक उपकरणानि सौविध्यानि तत्र तेषां कृते कल्पनीयः इति तत्र विचारः वर्तते। एवं यत्र सर्वेभ्यः समानरूपेण, यत्र सामान्यबालकानां कृते विशेषबालकानां कृते वञ्चितबालकानां कृते च समानरूपेण या शिक्षा दीयते सा शिक्षा समावेशी शिक्षा इति उच्यते। शिक्षा सामाजिक न्याय समानता प्राप्त्यर्थं च एकमात्रं प्रभावशालिनी साधनम्। यदि शिक्षा न भवति इदं जगत् अन्धकारमयं भविष्यति। अतः शिक्षा एव प्रथमं साधनं वर्तते सर्वान् विकासयितुं। बौद्धिकरूपेण ज्ञान परंपरा आदि यदि व्यक्तौ पूरणीयं चेत् शिक्षा एव प्रथमं साधनं वर्तते। अतः अत्र महिला वा भवतु, समाजेन वञ्चिताः भवतु, अन्ये निर्धनाः भवन्तु, सर्वेषां कृते प्रमुखं साधनं शिक्षा। यदि शिक्षा यदि प्राप्नुवन्ति चेत् अवश्यं ते भाविकाले स्वीय यत् किमपि अधीतवन्तः, यानि कौशलानि ते अधीतवन्तः तानि कौशलानि उपयुज्य जीवनं सुखेन यापयितुं शक्नुवन्ति इति भावनया शिक्षा मध्ये कस्यापि शिक्षाया कोऽपि वञ्चितः न स्यात् इति भावनया सर्वेषां कृते समान अवसरः दातव्यम् इति भावना तत्र वर्तते। एवं समतामूलक समावेशी शिक्षा सुसमाज निर्माणार्थम् अनिवार्य सोपानं वर्तते। यत्र सर्वेषां कृते समुन्नत्यर्थं राष्ट्र उत्थानार्थं च स्थानं विद्यते। इयं शिक्षानीतिः भारतदेशस्थ विद्यार्थिनां समुत्थानार्थं बाधकं विना सर्वेभ्यः अवसरं दास्यति। एवं राष्ट्रीय शिक्षानीतौ भारतीय शिक्षा प्रणाल्यां विद्यालयीय शिक्षा व्यवस्थायाः सर्वेषु स्तरेषु लिङ्गभेदस्य सामाजिक वर्गभेदस्य च न्यूनीकरणाय प्रयासः प्रचलति। तथापि बह्व्यः शिक्षानीतयः इदानीं यदि पश्यामः चतुर्थशिक्षानीतिः इयं वर्तते। पूर्वमपि शिक्षानीतयः तिस्रा नीतयः आगताः। इयं शिक्षानीतिः यदि वयं पश्यामः चतुर्थनीतिः वर्तते। एवं रूपेण लिङ्गभेद सामाजिक वर्गभेद इत्यादि न्यूनीकरणाय बहु प्रयासः कृते सति इदानीमपि अद्यापि दृश्यते। तद्यथा वयं पश्यामः चेत् प्राथमिककक्षातः द्वादशकक्षापर्यन्तं यावत् शिक्षा मध्ये नामाङ्कनस्य ह्रासः दृश्यते। विशेषतया तत्रापि प्राथमिकस्तरे यावन्तः बालाः प्रवेशं कुर्वन्ति तावन्तः बालाः उच्चकक्षासु अपि न भवन्ति। किमर्थं? तत्र सामाजिक बाधाः भौतिककारणानि भवन्ति। भौतिकसाधनानाम् अभावेन अपि विद्यालयस्य भवतु कलाशालायाः दूरे भवति चेत् बालिकां कोऽपि न प्रेषयन्ति। अतः साधनानाम् अभावेन, एवमेव भाषासम्बन्धी कुत्रचित् अरण्येषु सन्ति तेषां कृते भिन्नभाषा भवति, लौकिकभाषा प्रान्तीयभाषा भिन्ना भवति। तेषां कृते कोऽपि नेतृत्वरूपेण मोटिवेट् कर्तुं कोऽपि न सन्ति चेत् तेऽपि स्वीयपुत्रान् न प्रेषयन्ति अध्यापयितुम्। एवं बहूनि कारणानि सन्ति।
इदानीमपि एकविंशतिशताब्द्यां यदि वयं पश्यामः, बालः यदा प्राथमिकस्तरे एड्मिशन् कुर्वन्ति, तदनन्तरम् उच्चकक्षायां तावन्ताः संख्या न दृश्यते। उच्चकक्षासु माध्यमिकस्तरे न्यूनता जायमानः वर्तते। तद् निवारणार्थम् अस्माभिः किं करणीयमिति विचिन्त्य सर्वकारेण बहवः उपायाः उक्ताः वर्तन्ते। ते उपायाः अग्रे वयं पश्यामः, कथं तान् सर्वान् समाजेन वञ्चितान्, निर्धनान्, दिव्याङ्गान्, मातापितृविहीनछात्रान्, याचकरूपेण अटन्तः सन्ति बालान्, सर्वान् कथं वयम् आनयितुं शक्नुमः इति भावनया बहवः उपायाः तत्र शिक्षानीतौ उक्ताः सन्ति। तान् उपायान् वयं पश्यामः अग्रे। एवम् अत्र प्राथमिककक्षातः यदि वयं पश्यामः, 12कक्षापर्यन्तं नामाङ्कनं यथा भवति, अग्रिम उच्चस्तरेषु संख्या न्यूनाः दृश्यते। यदि तत्र पश्यामः चेत् तत्रापि माध्यमिक उच्चशिक्षाक्षेत्रे आधिक्यं वर्तते। तत्र के सन्ति, यथा सामाजिकरूपेण वञ्चिताः, आर्थिकरूपेण वञ्चिताः, दिव्याङ्गछात्राः, महिलाः, तृतीयप्रकृतिकाः, ट्रान्स्जेण्डर्, मातापितृविहीनाः बालाः, बालयाचकाः, एवं रूपेण विभिन्नप्रकारकाः बालाः शिक्षातः वञ्चिताः दृश्यन्ते। तत्र भिन्नानि कारणानि सन्ति, तान् अग्रे वयं पश्यामः। किमर्थम् एते सर्वेपि शिक्षाक्षेत्रे अद्यापि प्रताडिताः सन्ति, तत्र कारणानि वयम् अग्रे पश्यामः। तत्र कारणानि कानि इत्युक्ते, अनुसूचितजनजातीयानां छात्राणां कृते नामाङ्कने तत्र प्रथमं भवति निर्धनता। कुत्रचित् धनस्य अभावेन स्वीयपुत्रान् न प्रेषयन्ति। ते किं कुर्वन्ति, यदि पुत्रं यत्र कुत्रापि श्रमं प्रति, कार्यं प्रति प्रेषयामः चेत् धनम् आगच्छति, अद्यतनदिनस्य भोजनादिव्यवस्था भवति इति भावनया स्वयं पुत्रान् नीत्वा कार्येषु गच्छन्ति। कुत्रचित् तथापि वर्तते, स्वीयपुत्रान् कार्येषु प्रेषयन्ते, परन्तु विद्यां प्रति न प्रेषयन्ति। तत्र निर्धनता कारणं वर्तते। एवमेव अग्रे एकम् इतोपि कारणं वयं पश्यामः, सामाजिकप्रथा। सामाजिकप्रथा अपि इदानीं बहु न्यूनता अस्ति, परन्तु पूर्वं बहु अधिकमासीत्। तत्र बाल्यावस्थायां विवाहादि कारणं तदपि आसीत्। इदानीमपि बालिकानां कृते पश्यन्तु, प्रायः इदानीं इण्टर्मीडियेट् अनन्तरं, 10मीकक्षा अनन्तरं केचन मातापितरौ अग्रे उच्चशिक्षां प्राप्तुं न प्रेषयन्ति। कारणम्, अरे महिलानां कृते बहिर्गन्तव्यस्य का आवश्यकता इति भावना सर्वेषु वर्तते। सा भावना निवारणीया अस्माभिः। किमर्थम् इत्युक्ते, महिला अपि भारतदेशस्य मातृशक्तिः भवति। भारतदेशस्य विकासे महिला पुरुष सर्वैः मिलित्वा एव करणीयम्। अतः तत्र बालिकाभिः भवतु, केनापि सह अन्यायः न भवतु इति भावनया इयं शिक्षानीतिः अस्मान् प्रबोधयति, कथं तान् सर्वान् शिक्षां प्रति आनेतुम् उपायाः सन्ति इति अत्र दृश्यन्ते। इतोपि यदि वयं पश्यामः, भाषाभेदः कुत्रचित् वयं पश्यामः, अरण्येषु सन्ति, तेषां लम्बाडी भाषा भवति, तेषां प्रान्तीयभाषा भवति। तां भाषां ये भाषाविद्वांसः यदि तत्र यः कोऽपि भवति, तान् यदि वयं प्रबोधयामः, सः तत्रत्य जनान् सर्वान् मोटिवेट् कृत्वा, तेषां कृतेपि मार्गदर्शनं कृत्वा तत्रत्य बालान् विद्यालयं प्रति प्रेषयितुं तत्र मोटिवेशन् करोति। एवम् ऐतिहासिक-भौगोलिककारणानि अपि सन्ति। तत्र ऐतिहासिक-भौगोलिक इत्युक्ते, यदि वयं पश्यामः, ग्रामात् यदि कलाशाला दूरम् अस्ति चेत्, इदानीं वयं पश्यामः ओडिसाराज्ये इदानीं यत्र कुत्र बहुत्र अस्ति, परन्तु अधिकं यदि वयं पश्यामः, ओडिसा मध्ये यदि कलाशालां गन्तव्यं चेत् मिनिमम् 5 किलोमीटर्स्। तत्र बालिकां कथं प्रेषयन्ति जनाः? तेषां सदे सौविध्यानि न भवन्ति, ग्रामात् दूरे वर्तते कलाशाला। आफ्टर् 10th कथम् उच्चशिक्षाम्, उच्चमाध्यमिकस्तरे कथं प्रवेशं कारयितुं शक्नुवन्ति? एतादृशी समस्या निवारणाय तत्र उपायाः उक्ताः शिक्षानीतौ। अग्रे वयं पश्यामः, विद्यालयेषु कलाशालासु च प्रवेशस्य विषये उत्तममार्गदर्शिकानाम् अभावः। कुत्रचित् गाइडेंस ना होने के कारण भी कई लोगों के माता पिता उनकी शिक्षा आगे बढ़ाने में असमर्थ रह जाते हैं।
यदि अच्छे से कोई गाइडेंस मिल जाता है, बच्चे को अवश्य वो आगे 10th के बाद उच्च माध्यमिक स्तर में भी प्रवेश करा सकते हैं। इसलिए गाइडेंस भी बहुत अनिवार्य है। ये भी एक कारण है, सही गाइडेंस ना होने के कारण भी बच्चे को आगे शिक्षा के लिए नहीं भेज रहे हैं कई माता-पिता। तो इसलिए विभिन्न प्रकार के ये सब कारण हैं। अग्रे वयं पश्यामः समस्यानां निवारणोपाय। एताः समस्याः सन्ति, एतानि कारणानि सन्ति, भौगोलिकसमस्या अपि अस्ति, तत्र सामाजिकप्रथाः सन्ति, एवमेव निर्धनता अस्ति, विभिन्नानि मया इदानीं कारणानि उक्तानि। तैः कारणैः बहवः वञ्चिताः शिक्षायाः। एवम् इदं समस्यानां निवारणं कथं भवितुमर्हति, तत्र शिक्षामध्ये तत्र शिक्षानीतौ तत्र प्रदर्शितमस्ति। यदि बालिका अस्ति चेत् बालिकानां कृते सर्वकारपक्षतः विद्यालयगमनार्थं, कलाशालां प्रति गमनार्थं द्विचक्रिकायानं दातुं शक्यते। एवं यानानां सौविध्यं प्रकल्प्य तेषां कृते शिक्षायाम् अधिकं प्रवेशार्थं कथञ्चित् आकर्षणीयम् इति तत्र शिक्षानीतौ उक्तं वर्तते। एवमेव शिक्षायां प्रोत्साहनार्थं छात्रवृत्तिप्रदानं द्वितीयम् उपायः वर्तते। यदि वञ्चिताः सन्ति, यदि दिव्याङ्गः अस्ति, ट्रान्स्जेण्डर् अस्ति, तेषां कृते छात्रवृत्तिरूपेण धनं दत्वा कथञ्चित् तेषां कृते शिक्षां प्रति आकर्षणीयं, शिक्षां प्रति आनयनम् इति तत्र विद्यते। यदि दिव्याङ्गबालकानां कृते यदि पश्यामः, प्रत्येकस्य आवश्यकतानुगुणं शैक्षिक उपकरणानां प्रदानं। यदि कश्चन छात्रः दृष्टिबाधितः अस्ति चेत् तस्य कृते बृहत् अक्षरैः पुस्तकानाम् अरेञ्ज्मेण्ट् करणीयम्। एवमेव ब्रेल् लिपि रूपेण तत्र पाठ्यपुस्तकानां प्रिण्ट् कारणीयम्। एवमेव तेषां कृते यदि शारीरिकविकलाङ्गः अस्ति चेत् तस्य कृते व्हील् चेर् इत्यादि एवं बहूनि सौविध्यानि प्रकल्प्य छात्रान् सर्वान् शिक्षां प्रति आनयामः चेत् भारते ये निर्धनता सर्वं गच्छति। एवं उद्योगरहित रूपेण ये युवानः इदानीं ये सन्ति तेषां तत् सर्वं निवारयितुं शक्नुमः। सर्वेपि स्वीयपादौ स्थित्वा आत्मनिर्भरं भूत्वा स्वयं जीवनस्य धनार्जनं कर्तुं शक्नुवन्ति इति भावः तत्र वर्तन्ते। यतोहि भारते विद्यमानां जनानां सर्वेषां कृते कुत्रापि पश्यन्तु, कस्मिन्नपि कस्मिन् देशे पश्यन्तु, सर्वेभ्यः सर्वकारीय उद्योगः दातुम् असमर्थः भवति देशस्य कोऽपि सर्कारः भवतु। प्रत्येकस्य जनस्य कृते गवर्नमेंट जॉब सर्वकारीय उद्योगः दातुं समर्थः न भवति। परन्तु एतत् कर्तुं शक्नोति किं, सर्वेषु कानिचन कौशलानि विकासितुं शक्नोति। कानि तानि कौशलानि? केचन फोटोग्राफी कथं कर्तुं शक्नोति, तत्र गवर्नमेंट जॉब एव आवश्यकता नास्ति। इदानीं वयं पश्यामः, विवाहः भवति, गृहप्रवेशः भवति, तत्र अवश्यं फोटो स्वीकरणार्थम् एकं मनुष्यम् आह्वयामः। एवं रूपेण बहूनि कौशलानि तत्र शिक्षानीतौ उक्तानि सन्ति। तानि कौशलानि यदि तेषां कृते प्रदास्यामः, यदि दिव्याङ्गः भवतु तस्य कृते तत्र कथं, यदि पादेन कञ्जरः अस्ति चेत् तत्र उपविश्य कथं किं कर्तुं शक्नोति, उपविश्य कानि कार्याणि कर्तुं शक्नोति, तादृश कौशलानां प्रशिक्षणं दद्मः चेत् अवश्यं तत्र जेरक्स् एकवारं पश्यन्तु। यदि दिव्याङ्गः अस्ति, पादेन कञ्जरः अस्ति, सः किं कर्तुं शक्नोति? चैर् मध्ये उपविश्य जेरक्स् कारयितुं शक्नोति। जेरक्स् यन्त्रस्य प्रशिक्षणं यच्छन्तु। एवं तत्र बहूनि सौविध्यानि तेषां कृते प्रशिक्षणं दातुं तत्र उपायाः उक्ताः वर्तन्ते। एवं रूपेण भारते कोऽपि विना धनार्जन विना कोऽपि न भवति। सर्वेपि स्वीय जीवन सञ्चालनाय किञ्चिदपि धनम् अर्जनं करिष्यन्ति। तेन किं भवति, अस्माकं जीवनम् अन्येषाम् उपरि निर्भरः न भवति। स्वीय चलवाण्याः रिचार्ज् वयं कर्तुं शक्नुमः, स्वीय भोजनस्य व्यवस्था स्वयं कर्तुं शक्नुमः। यदि विकलाङ्गः भवति चेदपि वयं कस्यापि उपरि निर्भरः न भवामः। यदा अन्येषाम् उपरि निर्भरः भवामः, जीवनं दुःखमयं भवति। यदि स्वस्य हस्तौ यदि तिष्ठामः, सुखेन भवामः। एतादृशानि तत्र बहूनि सौविध्यानि तेषां कृते, ये दिव्याङ्गाः भवन्तु, ट्रान्स्जेण्डर् भवन्तु, एवं समाजेन वञ्चिताः जनाः भवन्तु, तेषां कृते विभिन्नकौशलानि प्रशिक्षणं यदि दास्यामः चेत् अवश्यं ते
जीवने सुखेन यापयितुं शक्नुवन्ति इति भावः तत्र वर्तन्ते शिक्षानीतौ। एवं दिव्यांगानां कृते विशेष प्रशिक्षित अध्यापकानां नियुक्तिः। यत्र दिव्यांगबालानां प्रवेशः विद्यालयं भवति तत्र विशेषरूपेण प्रशिक्षित अध्यापकानामपि नियुक्ति आवश्यकं भवति। अतः तेषामपि नियुक्तिः भविष्यति इति तत्र शिक्षानीतौ उक्तम्। एवमेव मुक्तविद्यालयशिक्षा, केचन बालाः यदि अधिकं दिव्यांगः वर्तते, सः विद्यालयं प्रति गन्तुम् असमर्थः वर्तते, तेषां कृते गृहे स्थित्वा पठितुम् अवकाशः वर्तते। एवमेव ट्रान्स्जेंडर् भवतु, समाजेन वञ्चितजनः भवतु, मुक्तविद्यालयाः ये सन्ति तैः विद्यालयैः स्वयम् अध्ययनं कर्तुं शक्नोति इति तत्र समस्यायाः निवारणं तत्र उक्तं वर्तते। एवमेव विद्यालयान् गन्तुम् असमर्थेभ्यो गभीरगहन दिव्यांगेभ्यः गृहाधारित शिक्षारूपेण विकल्पः भविष्यति। यदि गभीररूपेण दिव्यांगः वर्तते सः यदि गन्तुम् असमर्थः अस्ति तस्य कृते गृहे एव शिक्षाव्यवस्था करणीयः। ततः तत्र विचारः वर्तन्ते। एवं रूपेण भारते कोऽपि अशिक्षितः न भवति इति भावः। शिक्षायाः सार्वभौमीकरणे एते सर्वे उपायाः साहाय्यं करिष्यन्ति। अत्र पश्यन्तु, यदि कश्चन अस्माकं ग्रामे या समीपे यः कोऽपि दिव्यांगः अस्ति, सः गृहात् बहिः गन्तुम् असमर्थः भवन्ति, केचन पादाः न सन्ति, हस्ताः न भवन्ति, तेषां कृते कथं शिक्षा गृहे एव भवितुम् अर्हति इति तत्र उपायः उक्ताः वर्तन्ते। यत्र इतोपि किम् अस्ति समस्या निवारणाय, यत्र विद्यालयगमने दूरवसात् छात्राः कष्टम् अनुभवन्ति, तत्र जवाहर नवोदय विद्यालयवत् निःशुल्क छात्रावासानां निर्माणं कुर्मः चेत् गमनागमन समस्या दूरे यदि भवति चेत् तादृशी कष्टसमस्या गच्छति। अतः छात्राणां कृते छात्रावास व्यवस्था प्रकल्प्य तेषां कृते शिक्षां प्रति अवकाशः देयः इति। एवं सामाजिक आर्थिक रूपेण वञ्चितानां बालिकानां गुणवत्तापूर्ण शिक्षा प्रदानार्थं कस्तूरबा गान्धी बालिका विद्यालयानां विकासः। एते बालिका विद्यालयाः सन्ति। यदि बालिका निर्धन परिवारे जन्म प्राप्तवती, ते असमर्थाः सन्ति यदि शिक्षां प्रदातुं कारयितुं, तासां कृते बालिकानां कृते कस्तूरबा गान्धी बालिका विद्यालयः इतोपि अधिकाधिकविद्यालयानां निर्माणं भविष्यति इति उक्तं। तत्र यदि वयम् अस्माकं परितः ग्रामे वा परस्पर कुत्रापि निर्धनबालिकाः सन्ति, तेषां कृते अवकाशः भवितुम् अर्हति। एवं शिक्षाया वञ्चिताः न भवन्तु इति भावनया तत्र उक्तं वर्तते। एवं लिङ्ग आर्थिक सामाजिक रूपेण वञ्चितानां छात्राणां कृते समानरूपेण शिक्षा, व्यावसायिक शिक्षा च प्रदानम्। अत्र लिङ्गभेदकारणेन आर्थिक सामाजिक रूपेण वञ्चितानां ये वञ्चिताः सन्ति छात्राणां कृते समानरूपेण शिक्षा यदि दद्मः, तत्रापि व्यावसायिक शिक्षा, पूर्वं मया उक्तं, केचन यदि पैरों से नहीं चल सकते हैं, उन लोगों को हम क्या कर सकते हैं, बिठा के जेरेक्स जैसे चेयर में बैठ को कुछ कर सकते हैं, वो काम उनको सिखाइए। ऐसे बहुत सारे कौशल हैं, उनको यदि व्यावसायिक रूप में उनको सिखाएंगे तो बहुत सारा वो जीवन में उन्नति पाएंगे। जैसे एक और उपाय है, उसमें कहा है, जैसे कश्चन छात्रः यदि भोजन, हम देखते हैं विवाह आदि में भोजन प्लेट्स आते हैं, तो भोजन प्लेट बनाने के लिए व्यक्ति को ज्यादा श्रम नहीं होता, एक मिशन होता है, उसके अंदर कट करना होता है। तो तादृशं कौशलम यदि ये बड़े बड़े कार्यों को नहीं कर सकते हैं, तो ऐसे लोगों को ये छोटे छोटे उन प्लेट्स निर्माण करने का कौशल सिखाओ, और फोटोग्राफी करने का कौशल सिखाओ, ड्रोन कैमरा कैसे चलाना, ये बहुत सारे कौशलों को सिखाने के लिए इसमें उपाय बताया गया है व्यावसायिक शिक्षा के रूप में। एवमेव शिक्षकाः कक्षासु अभिरुच्यानुसारं शिक्षकस्यापि तत्र प्राधान्यं वर्तते। यदि छात्राणां कृते समानरूपेण शिक्षा देयं चेत् तत्र सर्वप्रथमं किं करणीयम्, अभिरुच्यानुसारं विभिन्नविषयेषु स्पर्धासु च प्रोत्साहनं कुर्युः। यदि शिक्षकः छात्रान् समये समये प्रोत्साहनं न करोति चेत् भागग्रहणं कर्तुं
यदि एवं करोतु एवं करोतु इति मोटिवेट् न करोति चेत् छात्राः अग्रे न गन्तुं शक्नुवन्ति। एवं शिक्षकस्य अपि तत्र प्राधान्यं कार्यं वर्तते सर्वेषां कृते, तत्र समाजेन वञ्चिताः भवतु, महिला भवतु, ट्रान्स्जेण्डर् भवतु, एवं निर्धनाः बालाः, याचकरूपेण बालाः, तान् सर्वान् आकर्षितुं किं करणीयं, तेषां कृते समये समये मार्गदर्शनं करणीयम्, अभिरुच्यानुसारं विषयाणां बोधनं, स्पर्धासु विभिन्नासु स्पर्धासु तन् मोटिवेट् करणीयं, प्रेषयन्तु इति अपि तत्र विषयः वर्तन्ते। एतैः उपायैः समाजे वञ्चिताः ये निर्धनाः, ट्रान्स्जेण्डर् एतैः सह यः अन्यायः भवति, शिक्षायाः ता वञ्चिताः भवन्ति, तत् सर्वं दूरे भविष्यति इति तत्र विषयाः उक्ताः वर्तन्ते। यदि प्रतिभाशाली सन्ति चेत् तेषां कृते मेधाविभ्यः विशेषछात्रावासः, सेतुपाठ्यक्रमः, शुल्कत्यागः इत्यादि उपायाः तत्र उक्ताः वर्तन्ते। यदि प्रतिभाशाली सन्ति तेषां कृते किं करणीयम्, इतोपि विशेषकक्षाः प्रचालनीयाः, तत्र पाठ्यक्रमरूपेण समायोजित्वा एकसप्ताहपर्यन्तं सेतुपाठ्यक्रमः सञ्चाल्य तत्र तेषां कृते विशेषज्ञानं दातुं शक्नुमः। एवं यदि प्रतिभावन्तः सन्ति चेत् तेषां कृते किं, शुल्कत्यागः, कुत्रचित् तेषां कृते शुल्कः न स्वीकुर्मः चेत् ते इतोपि अधिकं स्वीय प्रतिभाम् अधिकं प्रदर्शयन्ति। एवमेव जनजाति बहुलप्रदेशेषु माध्यमिकविद्यालयेषु एनसीसी विंग उद्घाट्यते चेत् अनेन छात्राणां स्वाभाविक प्रतिभा रक्षासेनासु प्रेरिताः भवेयुः। किमुक्तं, यदि विद्यालयेषु एनसीसी विंग यदि ओपन् कुर्मः, तत्र शारीरिकरूपेण मानसिकरूपेण सुदृढाः भवन्ति। एवमेव तान् छात्रान् अस्माकं रक्षासेना प्रति प्रेषयन्तु। एवं अन्येषु क्षेत्रेषु अपि यदि नेवी मध्ये कुत्रापि एतादृशं मध्ये मध्ये विद्यालये वा भवतु, कलाशाले भवतु, एनसीसी माध्यमेन यदि ट्रैनिंग दापयित्वा अनन्तरं तेषां कृते विभिन्नमार्गान् सूचयन्तु। ते यदि सेना मध्ये गन्तुं प्रेरयन्तु, नो चेत् अन्यत्र कुत्र कुत्र अवकाशाः सन्ति तान् प्रेरयितुं शक्नुमः इति। एवं मध्ये मध्ये एनसीसी रूपेण प्रशिक्षणं दद्मः चेत् ते इतोपि प्रशिक्षिताः भवन्ति चेत् विभिन्न सामर्थ्यं स्वीकृत्य अग्रे देशस्य कृते, देशस्य विकासे सहयोगिनः भवन्ति इति भावः तत्र दृश्यन्ते। इतोपि तत्र किमुक्तं, विद्यालयीय पाठ्यक्रमे सकल व्यक्तिभ्यः सम्मानं, सहानुभूतिः, सहिष्णुता, मानवाधिकारः, लैंगिक समानता, अहिंसा, वैश्विक नागरिकता समावेशनं च अंतर्भविष्यन्ति। यदि विद्यालय पाठ्यक्रमे सकल व्यक्तिभ्यः, प्रत्येक व्यक्ति किं चिन्तयति, मया सह कोऽपि दुर्व्यवहारः न कुर्यात् इति चिन्तयन्ति। तद्वत् यदि प्रत्येक व्यक्ति अन्यैः सह अपि व्यवहारः न करोति चेत् सर्वेपि सुखिनः भवन्ति। तत्र किम् उक्तं, सकल व्यक्तिभ्यः सम्मानं। यदि परस्परं वयं, सः निम्नवर्गीयः भवतु, ट्रान्स्जेंडर भवतु, निर्धनः भवतु, तैः साकं मनुष्यजातिवत् वयमपि मनुष्यः, तेपि मनुष्यः। मनुष्य को मनुष्य की तरह ही देखना है, उनको सम्मान के भाव से देखना है, किसी को निम्न जाति से नहीं देखना है। ये भाव हमारे को शिक्षा नीति हमारे को समझाती है। इसलिए यहाँ कहा है, शिक्षा नीति में यदि हम ऐसी पाठ्यक्रम को जोड़ेंगे जिससे सभी मनुष्य इस पाठ्यक्रम को पढ़ के प्रत्येक मनुष्य के साथ सम्मान के भाव से रहेंगे, सहानुभूति प्रदर्शन करेंगे, सहिष्णुता अपने अंदर बढ़ाएंगे, मानवाधिकार को जानेंगे, लैंगिक समानता का विषय को जानेंगे, तो कभी भी किसी व्यक्ति के साथ हम दुराचार नहीं करेंगे। इसलिए इस शिक्षा नीति में पाठ्यक्रम को ऐसे मूल्यों से युक्त जोड़ने की बातें कहा गया है। अहिंसा आदि भावों को यदि हम बच्चों को शिक्षा पाठ्यक्रम में यदि जोड़ेंगे, अहिंसा युक्त विषयों को यदि जोड़ेंगे, बच्चा अवश्य आगे बढ़कर देश के लिए, समाज के लिए, परिवार के लिए कल्याणमय होगा।
न कि हिंसक। इस प्रकार शिक्षा नीति में अस्यां शिक्षा नीत्यां बहवः उपायाः उक्ताः वर्तन्ते। कथं तान् सर्वान् समावेशी रूपेण योजयितुं शक्नुमः इति भावान् तत्र उक्ताः वर्तन्ते। इतोपि तत्र उक्तं वर्तते पाठ्यक्रमे विभिन्न संस्कृति धर्म भाषा लिंग आधारित परिचय आदि विषये ज्ञानम् अंतर्निहितं भविष्यति, येन विविधतां प्रति सम्मानं संवेदनशीलता च विकास्यते। विविधता अस्ति अस्माकं भारते, वयं पश्यामः केचन धर्मं प्रति अपि सम्मानभावना भवति चेत् कदापि अस्माकं देशे कोलाहलः न भवति, भ्रष्टाचारः न भवति। अवगतवन्तः? अत्र विभिन्न संस्कृति प्रति अस्माकं संस्कृति सनातन संस्कृति अस्ति। एवमेव केषाञ्चन जीसस् अनुसरणं कुर्वन्ति, तेषां संस्कृति भिन्नं भवति, तेषां मुस्लिं जनानां किञ्चित् भिन्नं संस्कृति भवति। एवं सर्वेषां संस्कृतिभिः प्रति अस्माकं सम्मानं स्यात् इति भावः तत्र संस्कृतौ शिक्षा मध्ये उक्तः वर्तन्ते। संवेदनशीलता तत्र सर्वत्र प्रदर्शनीया इति भावना तत्र वर्तन्ते। केनापि सह यदि वयं हैन्दवः, ते मुस्लिं जनाः, तैः साकम् एवं कुर्वन्ति, एवं कुत्रापि न, सर्वे सह समभावः, विविधतां प्रति सम्मानं। तत्र विविधता अस्ति अस्माकं भारतदेशे, तो विविधतां यदि सम्मानं कुर्मः, वयं सर्वे परस्परं मैत्रीभावनया निवसितुं शक्नुमः इति विषयः तत्र बहु सम्यक् वर्णिताः सन्ति। अन्तिमः विषयः उपसंहारः इति वयं पश्यामः। इयं शिक्षानीतिः 2020 शिक्षानीतिः भारतीय जनपरम्परायाः, ज्ञानपरम्परायाः नैतिक सामाजिक मनोवैज्ञानिक प्रजातान्त्रिक आध्यात्मिक मूल्ययुक्ता विद्यते। यदि छात्रेषु पाठ्यक्रमे एवं आध्यात्मिक मूल्यानि, नैतिक मूल्यानि, सामाजिक मूल्यानि, प्रजातान्त्रिक मूल्यानि यदि योजयामः, अवश्यं ते बालाः केनापि सह, दिव्याङ्गछात्रैः सह, समाजेन वञ्चितैः सह कदापि दुर्व्यवहारः न करिष्यति। यतोहि सः उत्तम मूल्ययुक्त शिक्षणं प्राप्नोति, अतः सः अन्यैः सह उत्तम व्यवहारं प्रदर्शयति। अतः शिक्षायां यदि उत्तम मूल्यानि भवन्ति चेत् अवश्यं ते बालाः उत्तमनागरिकाः, राष्ट्रस्य रक्षणे, भारतीय ज्ञानपरम्परायाः, सनातनधर्मस्य या संस्कृतिः वर्तते, सर्वदा परोपकारार्थम् इदं शरीरम् इति भावनया सर्वेपि विकस्यन्ते। एवम् अस्माकं संस्कृति अस्मान् सर्वान् बोधयति। इयं शिक्षानीति मनोवैज्ञानिक प्रजातान्त्रिक आध्यात्मिक मूल्ययुक्ता विद्यते। इयं नीतिः देशस्य सर्वेषां नागरिकाणां सर्वेषु क्षेत्रेषु सम्पूर्णविकासाय महत्त्वपूर्णा विद्यते। इतोपि वयं पश्यामः, इयं शिक्षानीति ज्ञानसम्पन्न न्यायपूर्णसमाजस्य, इदानीं पश्यन्तु, वयं यदि पुरातन शिक्षायां यदि वयं पश्यामः, सर्वत्र किमस्ति, अस्माकं संस्कृतेः विषयाः बहु न्यूनाः दृश्यन्ते। अतः अस्यां शिक्षानीतौ बहु मूल्ययुक्तविषयान्, संस्कारयुक्तविषयान् योजयितुं तत्र उक्ताः वर्तन्ते। पूर्वतनशिक्षायां यदि वयं पश्यामः, तत्र टिपु सुल्तान् विषये, हैदराली विषये बहु ये आक्रान्ताः अस्माकं भारतदेशस्य उपरि आक्रमणं कृतवन्तः, तेषां कृते विषयाः अधिकाः दृश्यन्ते। कुत्रापि भारतस्य रक्षणे ये समर्थः वीराः, अब्दुल कलाम जैसे महापुरुषाः, तादृशानां विषये बहु न्यूनाः इदानीं दृश्यन्ते। परन्तु पूर्वतन पाठ्यक्रमे तथा नास्ति। तत्रापि कारणं वर्तते। तेनैव भारतीयजनतासु इदानीं अन्यधर्मं प्रति, अन्यसंस्कृति प्रति सम्मानभावः न दृश्यते। अन्यधर्मं प्रति यदि संस्कारः, अन्यधर्मं प्रति सम्मानः आवश्यकम् अस्ति चेत् इयं शिक्षानीति अत्यन्त आवश्यकी वर्तते। अत्र
इयं शिक्षानीतिः राष्ट्रीयशिक्षानीतिः प्रत्येकं व्यक्तेः सर्वजनसामर्थ्यम् अभिवृद्धये सर्वेषु जनेषु यत् सामर्थ्यं वर्तते तद् अभिवर्धने महत् बलं प्रददाति। इयं शिक्षानीतिः अस्माकं भारतदेशस्य आर्थिकरूपेण, नैतिकरूपेण, सामाजिकरूपेण सुविकासाय बहु आवश्यकी भवति। एवं रूपेण यदि अस्यां शिक्षानीत्यां ये विषयाः उक्ताः वर्तन्ते यदि तान् वयं जीवने अनुसरामः चेत् जीवने अस्माकं भारतदेशस्य प्रत्येकस्य नागरिके यदि मूल्ययुक्त जीवनं भवति चेत् केनापि सह यः व्यवहारः अस्मभ्यः न रोचते तादृशः व्यवहारः अन्यैः सह अपि न करणीयः इति भावः सर्वेषु जागरणं भवति। अनया शिक्षानीत्या पाठ्यक्रमे संस्कृतमूल्ययुक्त नैतिकमूल्ययुक्त विषयाः भवन्ति। तेन बालः पठित्वा जीवने एतादृश अहिंसा परमो धर्मभावान् विकास्यते। एवमेव भारतदेशस्य सर्वविधरक्षणाय स्वीयप्राणं समर्पयति। इदानीं पश्यन्तु कुत्रचित् भारतदेशस्य कुत्रापि किमपि करणीयं चेत् रेलयानं भग्नं कुर्वन्ति। किमर्थं तत्र कारणम् अशिक्षा एव कारणमस्ति। यदि तेषु नैतिकमूल्यानि आध्यात्मिकमूल्यानि यदि जीवनमूल्यानि भवन्ति चेत् तथा न कुर्वन्ति। यदि यद् नष्टं कृतं तद् पुनः निर्माणे कियान् समयः भवति, कियत् धनम् आवश्यकमस्ति, परन्तु स्वीय मनसि यदागतं नष्टं करणीयं देशस्य कृते किमपि तो नष्टं कुर्वन्ति झटिति। तद् निर्माणे कियान् कालः अपेक्षते, बहु कालः अपेक्षते। तादृशाः पुरुषाः भ्रष्टाचारिणः दुराचारिणः इदानीं भारते बहवः सन्ति, परन्तु तान् किमपि कर्तुं न शक्नुमः। परन्तु कर्तुं किं शक्नुमः? आगामिकाले अस्माकं भारतस्य प्रत्येकनागरिकः उत्तमस्वभावः, उत्तमसंस्कृतज्ञः, उत्तमसनातनधर्मयुक्तः, परोपकारभावीयः, यदि वसुधैवकुटुम्बकभावनीयः समस्या अस्ति चेत् समस्यायाः निवारणं कर्तुं शक्यते। परन्तु समस्यायाः समाधानम् एतद् न भवति। नष्टं कुर्मः। अरे यदि वयम् एकं वस्तुं नष्टं कुर्मः चेत् निर्माणे यदि भवतां सामर्थ्यं नास्ति कथं नष्टं करणस्य अधिकारः? एवं बहुषु विषयेषु तत्र उक्तं वर्तते। यदि बालानां कृते समान अवसरः प्रदातुं मुख्यतया तत्र समावेशी इत्युक्ते न केवलं दिव्यांगजनैः प्राधान्यता वर्तते, तत्र मया उक्तं सामाजिकरूपेण वञ्चिताः, तत्र एससी एसटी अनुसूचित जनजाति सर्वेपि जनाः तत्र आगच्छन्ति। एवमेव अन्येपि निर्धनाः सन्ति, आर्थिकरूपेण पृष्ठे ये सन्ति तैः साकमपि समव्यवहारः भवतु। एवमेव समाजेन वञ्चिताः प्रथाकारणेन परम्पराकारणेन केचन न प्रेषयन्ति विद्यालयं प्रति, महिलाः ताभिः सह अपि समव्यवहारः भवतु। न केवलं दिव्यांगः अपि तत्र वर्तन्ते। दिव्यांगैः साकं ट्रान्स्जेंडर् अपि, महिला अपि, निर्धना बालाः एवं समाजवञ्चितजनाः सर्वान् स्वीकृत्य तत्र उक्तं वर्तते। सर्वेषां कृते शिक्षा कथं व्यवस्था करणीया, तेषां समस्या निवारणाय द्विचक्रिकायानं भवतु, छात्रवृत्ति भवतु, एवमेव छात्रावास व्यवस्था भवतु, मुक्तशिक्षा व्यवस्था भवतु। एवं बहु उपायाः तत्र अस्यां शिक्षानीतौ उक्ताः वर्तन्ते। यदि तान् उपायान् उपयुज्य वयं समन्यायं कुर्मः, सर्वेषां कृते समरूपेण व्यवस्थां कुर्मः चेत् शिक्षानीतौ यदुक्तं तद् सफलं भविष्यति। एवं मम विषयः वर्तते। एवं रूपेण मया यत् अध्ययनं कृतं तत् सम्बद्धं मया उक्तं। तत्र यत्र कुत्रापि भाषणे भवतु या भवतां मनसि किमपि दुःखमयं विषयम् उक्तं चेत् क्षम्यताम्। एवं रूपेण बहु उपायाः उक्ताः वर्तन्ते। यदि तान् उपायान् उपयुज्य सर्वेपि, यदि इदानीं वयं सर्वे शिक्षकाः, सर्वेषां कृते समन्यायः भवतु, समान अवसरः भवतु इति भावनया तेषां कृते प्रकल्पयामः चेत् शिक्षानीतेः उत्तमोत्तम उपयोगः भवति इति अर्थः।
धन्यवादः महोदय। धन्यवादः सर्, बहुत बहुत एतावत् एवं रूपेण तत्र विषयाः वर्तन्ते महोदय। अस्तु अस्तु, बहु सम्यक् अस्ति, उत्कृष्ट व्याख्यानं संस्कृतसौर्यं बहु उत्कृष्टव्याख्यानमस्ति महोदय। विद्यालयशिक्षा कीदृशा भवति सम्पूर्ण आं महोदय। एक व्याख्यानस्य विद्यालयशिक्षा कीदृशा भवति, कौशलस्य आवश्यकता अस्ति। विद्यालयस्तरे यदि ज्ञानम् अस्ति, शिक्षकस्य किं किं कौशल और व्यवसाय शिक्षा भवति कि सरकारी नौकरी नास्ति, किन्तु व्यवसाय शिक्षा भवति, कौशलस्य विकासं करोतु। सत्यं। बहु शुभं महोदय, उत्कृष्ट व्याख्यानं, बहुत बहुत धन्यवादः। और अत्र किं भवति महोदय, वयमपि तथैव आसीत्, इदानीं ज्ञानं प्राप्तं। पूर्वं किम् अस्ति, गवर्नमेंट जॉब आगच्छति इति विचिन्त्य सर्वेपि जीवनं यापयन्ति। अरे गवर्नमेंट जॉब आगच्छति इति सर्वेषां कृते केन्द्रसर्वकारः भवतु राज्यसर्वकारः सर्वेभ्यः प्रजाभ्यः दातुम् असमर्थः। केषाञ्चन कृते दास्यति, ये अवशिष्टाः किं कुर्युः, तेषां कृते बहु उपायाः उक्ताः वर्तन्ते, विभिन्न कौशलानि सन्ति, विभिन्नानि कौशलानि। महोदय एक वाक्यम् उक्तवान्, तर्हि कौशलस्य यूट्यूब मध्ये यदि मनोरञ्जनस्य कृते भवान् दृष्टवान्, पश्यतु, यूट्यूब माध्यमे मनोरञ्जन अस्ति, मनोरञ्जन माध्यमेन कौशलस्य विकासं करोतु, बहवः सर्वं व्यवसायं प्राप्तं, बहवः छात्राः व्यवसायं निर्माणं कृत्वा तत्र। तो भवान् एकं संस्कृतसौर्यम् उत्कृष्ट व्याख्यानमस्ति महोदय, बहुत बहुत धन्यवादः, शोभनम्।